श्रीगुरुभ्यो नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् मुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणाम् ब्रह्मणस्पतान शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाचिनीवती धीरामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यभूतोतैषभे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषु शिवतमा शिवं बभूवते धनुः शिवाशरव्या यातवतया नो रुद्रमृडय याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशी यामिषुं गिरिशन्तहस्ते बिभर्षस्तभे शिवां गिरद्भृतां कुरु माहि गुंसेः पुरुषं जगत् शिवेण वचसात्मा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगत यक्ष्मगुं सुमना असत् अध्यवोचदधिभक्ता प्रथमो देव्योऽभिषगे अहीगुश्च सर्वान् जम्बयन् सर्वाच्च यादु धान्या असौव्यस्ताम्रो अरुणौदबभ्रुः सुमङ्गला ये क्षेमागुं रुद्राभितो दिक्षुश्रता सहस्रसो वैशाखं हेडहीमहे असौव्यो वसर्पदनेलग्रीवोऽभिलोहितः उदैनं गोपा अदृशन्नदृशन्नुदार्यः उदैनं विश्वा भूतानि सदृष्टो मृडयातिना नमो अस्तु नीलग्रीवाय सहस्राच्छाय मीडुषे असो ये अस्य सत्त्वा नोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुपयोराग्निहोर्त्याम् याश्च ते हस्तैषवः पराथा भगवो वप अवदत्य धनुस्त्वघुं सहस्राच्च शतशुधे निशीर्षल्याणां मुखा शिवो नः सुमना भव विज्जिन्दनर्कवर्धिनो विशल्यो बाणभागुम् उत अनेशन्नस्येषभ आभुरश्शनि शङ्गतिः याते हे धर्मे दुष्टमहस्ते बभूव देदनो तयास्मान् विश्वदस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायान तथाय दृष्टवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिथे धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो येषु तिस्तभारे अस्मन्निदेहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्राय च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रथरणाय चोत्तरणाय च नमः आचार्याय च लाभ्याय च नमः
षष्प्याय च फेन्याय च नमः शिखत्याय च प्रभाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेऽहमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेऽहमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेऽहमामृतात् सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे श्रेयमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे श्रेरं च मे यश्च मरुतं च मे अमृतं च मे यत्तं च मे रामयश्च मे देवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे वयं च मे युगं च मे शयनं च मे शोषा च मे सुधिनं च मे ॐ शान्तिः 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 कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः हरेण नाकं निहितं गुहायां विभ्राजनेतत् यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् सन्न्यासयोगात् जतयः शुद्धसत्त्वाः ते ब्रह्मलोके दुपरान्तकाले परामृतात् परिमुच्यन्ते सर्वे नखलं विभापं परमेश्वरबोधं यत्पुण्डरीकं पुरमध्यसग्रस्तं तत्रापि दघ्नं गगनं विशोकस्तस्मिन् यदन्तदुपासितव्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते स प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः महेश्वरः ॐ स्वस्ति प्रजाभ्यां परिपालयन्त्या न्यायेन मार्गेण महीं महिषाः ओ ब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ओम् जय जय गजानना गणनाथा जय गजानना गणनाथा जय जय गजानना गणनाथा गजानना गणनाथ गौरी नंदन हे गणनाथा
गणराधा ओम जगजननी साई माता ओम जगजननी साई माता
लाला जय जय गोपाल गोविंद हरि गोपाल हरि राधा रमण हरि गोविंद
भवन्तु। शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।